कवचम् वक्ष्ये प्रह्लादेनोदितम् पुरा सर्वरक्षाकरम् पुण्यम् सर्वोपद्रवनाशनम् स्वाहा सर्वसम्पत्करम् चैव स्वर्गमोक्षप्रदायकम् ध्यात्वा नृसिंहम् देवेशम् हेमसिंहासनस्थितम् स्वाहा विवृत्तास्यम् त्रिनयनम् शरदिन्दुसमप्रभम् लक्ष्म्यालिङ्गितवामाङ्गम् विभूतिविरूपाश्रितम् स्वाहा चतुर्भुजम् कोमलाङ्गम् स्वर्णकुण्डलशोभितम् श्रिया सुशोभितोरस्कम् रत्नकेयूरमुद्रितम् स्वाहा तप्तकाञ्चन सङ्काशम् पीतनिर्मलवाससम् इन्द्रादिसुरमौलिष्टस्फुरन्माणिक्यदीप्तिभिः स्वाहा पदद्वन्द्वम् शङ्खचक्रादिहेतिभिः गरुत्मता च विनया स्तूयमानम् मुदान्वितम् स्वाहा स्वहृत्कमलसंवासम् कृत्वा कवचम् पठे नृसिंहो मे शिरः पातु लोकरक्षात्मसम्भवः स्वाहा सर्वगोपिस्तम्भवासः फालम् मे रक्षतु ध्वनिम् नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्वाहा स्मृतिम् मे पातु नृहरिः मुनिवर्यस्तुतिप्रियः नासम् मे सिंहनासस्तु मुखम् लक्ष्मीमुखप्रियः स्वाहा सर्वविद्यादिपः पातु नृसिंहो रसना मम वक्त्रम् पात्विन्दुवदनम् सदा प्रह्लादवन्दितः स्वाहा नृसिंहः पातु मे कण्ठम् स्कन्धौ भूधरार्थकृत् दिव्यास्त्रशोभितभुजो नृसिंहः पातु मे भुजौ स्वाहा वरदो नृसिंहः पातु सर्वतः हृदयम् योगिसाध्यश्च निवासम् पातु मे हरिः स्वाहा मध्यम् पातु हिरण्याक्ष वक्षः कुक्षिविदारणः नाभिम् मे पातु हरिः स्वनाभिब्रह्म संस्तुतः स्वाहा कोटयः कट्याम् यस्यासौ पातु मे कटिम् गुह्यम् मे पातु गुह्यानाम् मन्त्राणाम् गुह्यरूपधृक् स्वाहा मनोभवः पातु जानुमीनररूपधृक् जङ्घे पातु धराभारहर्तायोऽसौ नृकेसरी स्वाहा पातु पादौ मे नृहरीश्वरः सहस्रशीर्षा पुरुषः पातु मे सर्वशस्तनम् स्वाहा महोग्रः पूर्वतः पातु महावीराग्रजोभितः महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ स्वाहा पश्चिमे पातु सर्वेषु दिशि मे सर्वतोमुखः नृसिंहः पातु वायव्याम् सौम्याम् भीषणविग्रहः स्वाहा
मान्यां पातु भद्रो मे सर्वमङ्गलदायकः संसारभयतः पातु मृत्योर्मृत्युर्मृकेसरी स्वाहा गच्छन्तम् गर्जयन्तम् निजभुजपटलम् स्फोटयन्तम् हरन्तम् गच्छन्तम् गर्जयन्तम् निजभुजपटलम् स्फोटयन्तम् हरन्तम् स्वाहा दीप्यन्तम् तापयन्तम् दिवि भुवि दितिजम् क्षेपयन्तम् क्षिपन्तम् दीप्यन्तम् तापयन्तम् दिवि भुवि दितिजम् क्षेपयन्तम् क्षिपन्तम् स्वाहा क्रन्दन्तम् रोषयन्तम् दिशि दिशि सततम् संहरन्तम् हरन्तम् क्रन्दन्तम् रोषयन्तम् दिशि दिशि सततम् संहरन्तम् हरन्तम् स्वाहा वीक्षन्तम् घूर्णयन्तम् करनिकरशतैर्दिव्यसिंहम् नमामि वीक्षन्तम् घूर्णयन्तम् करनिकरशतैर्दिव्यसिंहम् नमामि स्वाहा नृसिंहकवचम् वक्ष्ये प्रह्लादेनोदितम् पुरा सर्वरक्षाकरम् पुण्यम् सर्वोपद्रवनाशनम् स्वाहा सर्वसम्पत्करम् चैव स्वर्गमोक्षप्रदायकम् ध्यात्वा नृसिंहम् देवेशम् हेमसिंहासनस्थितम् स्वाहा विवृत्तास्यम् त्रिनयनम् शरदिन्दुसमप्रभम् लक्ष्म्यालिङ्गितवामाङ्गम् विभूतिविरूपाश्रितम् स्वाहा चतुर्भुजम् कोमलाङ्गम् स्वर्णकुण्डलशोभितम् श्रिया सुशोभितोरस्कम् रत्नकेयूरमुद्रितम् स्वाहा काञ्चन सङ्काशम् पीतनिर्मलवाससम् इन्द्रादिसुरमौलिष्टस्फुरन्माणिक्यदीप्तिभिः स्वाहा हीराधितपदद्वन्द्वम् शङ्खचक्रादिहेतिभिः गरुत्मता च विनयात् स्तूयमानम् मुदान्वितम् स्वाहा संवासम् कृत्वा लुकवचम् पठेत् नृसिंहो मे शिरः पातु लोकरक्षार्थसम्भवः स्वाहा सर्वगोपिस्तम्भवासः फालम् मे रक्षतु ध्वनिम् नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्वाहा मे पातु नृहरिः मुनिवर्यस्तुतिप्रियः नासम् मे सिंहनासस्तु मुखम् लक्ष्मीमुखप्रियः स्वाहा सर्वविद्याधिपः पातु नृसिंहो रसनाम् मम वक्त्रम् पात्विन्दुवदनम् सदा प्रह्लादवन्दितः स्वाहा पातु मे कण्ठम् स्कन्धौ भूमकरार्थकृत् दिव्यास्त्रशोभितभुजो नृसिंहः पातु मे भुजौ स्वाहा करौ मे देववरदौ नृसिंहः पातु सर्वतः हृदयम् योगिसाध्यश्च निवासम् पातु मे हरिः स्वाहा पातु हिरण्याक्ष
पक्षिविदारणः नाभिं मे पातु बृहरिः स्वनाभि ब्रह्म संस्तुतः स्वाहा ब्रह्माण्डकोटयः कट्यां यस्यासौ पातु मे कटिम् गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपधृक् स्वाहा मनोभवः पातु जानुमीनररूपधृक् जङ्घे पातु धराभारहर्ता योऽसौ नृकेसरी स्वाहा सुरराज्यप्रदः पातु पादौ मे बृहरीश्वरः सहस्रशीर्षः पुरुषः पातु मे सर्वशस्तनुः स्वाहा पूर्वतः पातु महावीराग्रजोभितः महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ स्वाहा पश्चिमे पातु सर्वेषु दिशि मे सर्वतोमुखः नृसिंहः पातु वायव्यां सौम्यां भीषणविग्रहः स्वाहा पातु भद्रो मे सर्वमङ्गलदायकः संसारभयतः पातु मृत्योर्मृत्युर्नृकेसरी स्वाहा गर्जन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हरन्तम् गर्जयन्तं निजभुजपटलं स्फोटयन्तं हरन्तं स्वाहा दीप्यन्तं तापयन्तं दिवि भुवि दितिजं क्षेपयन्तं क्षिपन्तं दीप्यन्तं तापयन्तं दिवि भुवि दितिजं क्षेपयन्तं क्षिपन्तं स्वाहा क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं हरन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं हरन्तं स्वाहा वीक्षन्तं घूर्णयन्तं करनिकरशतैर्दिव्यसिंहं नमामि वीक्षन्तं घूर्णयन्तं करनिकरशतैर्दिव्यसिंहं नमामि स्वाहा कवचं वक्ष्ये प्रह्लादेनोदितं पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं स्वाहा सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितं स्वाहा दास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्म्यालिङ्गितवामाङ्गं विभूतिविरूपाश्रितं स्वाहा चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं श्रिया सुशोभितोरस्कं रत्नकेयूरमुद्रितं स्वाहा काञ्चन सङ्काशं पीतनिर्मलवाससम् इन्द्रादिसुरमौलिष्टस्फुरन्माणिक्यदीप्तिभिः स्वाहा विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता च विनयात् स्तूयमानं मुदान्वितं स्वाहा स्वहृत्कमलसंवासं कृत्वा कवचं पठेत्
नृसिंहो मे शिरः पातु लोकरक्षार्थसम्भवः स्वाहा सर्वगोपिस्तम्भवासः फालं मे रक्षतु ध्वनिम् नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्वाहा स्मृतिं मे पातु नृहरिः मुनिवर्यस्तुतिप्रियः नासं मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः स्वाहा सर्वविद्याधिपः पातु नृसिंहो रसना मम वक्त्रं पात्विन्दुवदनं सदा प्रह्लादवन्दितः स्वाहा नृसिंहः पातु मे कण्ठं स्कन्धौ भूमधरातकृत् दिव्यास्त्रशोभितभुजो नृसिंहः पातु मे भुजौ स्वाहा नृसिंहः पातु सर्वतः हृदयं योगि साध्यश्च निवासं पातु मे हरिः स्वाहा मध्यं पातु हिरण्याक्ष वक्षः कुक्षिविदारणः नाभिं मे पातु हरिः स्वनाभिब्रह्म संस्तुतः स्वाहा यस्यासौ पातु मे कटिम् गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपधृक् स्वाहा मनोभवः पातु जानुमीनररूपधृक् जङ्घे पातु धराभारहर्तायो सौर्यकेसरी स्वाहा पादौ मे नृहरीश्वरः सहस्रशीर्षा पुरुषः पातु मे सर्वशस्तमं स्वाहा महोग्रः पूर्वतः पातु महावीराग्रजोभितः महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ स्वाहा पश्चिमे पातु सर्वेषु दिशि मे सर्वतोमुखः नृसिंहः पातु वायव्यां सौम्यां भीषणविग्रहः स्वाहा ईशान्यां पातु भद्रो मे सर्वमङ्गलदायकः संसारभयतः पातु मृत्योर्मृत्युर्मृगेसरी स्वाहा गर्जयन्तं निजभुजपटलं स्फोटयन्तं हरन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हरन्तं स्वाहा दिव्यन्तं तापयन्तं दिवि भुवि दितिजं क्षेपयन्तं क्षिपन्तं दिव्यन्तं तापयन्तं दिवि भुवि दितिजं क्षेपयन्तं क्षिपन्तं स्वाहा क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं हरन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं हरन्तं स्वाहा वीक्षन्तं घूर्णयन्तं करनिकरशतैर्दिव्यसिंहं नमामि वीक्षन्तं घूर्णयन्तं करनिकरशतैर्दिव्यसिंहं नमामि स्वाहा नृसिंहकवचं वक्ष्ये प्रह्लादेनोदितं पुरा सर्वरक्षाकरं पुण्यं
सर्वोपद्रवनाशनं स्वाहा सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकम् ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितं स्वाहा विवृत्तास्यं त्रिनयनम् शरदिन्दुसमप्रभम् लक्ष्म्यालिङ्गितवामाङ्गम् विभूतिनिरुपाश्रितम् स्वाहा चतुर्भुजम् कोमलाङ्गम् स्वर्णकुण्डलशोभितम् श्रिया सुशोभितोरस्कम् रत्नकेयूरमुद्रितम् स्वाहा काञ्चन सङ्काशम् पीतनिर्मलवाससम् इन्द्रादिसुरमौलिष्टस्फुरन्माणिक्यदीप्तिभिः स्वाहा लीलाधितपदद्वन्द्वम् शङ्खचक्रादिहेतिभिः गरुत्मता च विनयात् स्तूयमानम् मुदान्वितम् स्वाहा कमलसंवासम् कृत्वा कवचम् पठेत् नृसिंहो मे शिरः पातु लोकरक्षार्थसम्भवः स्वाहा सर्वगोपिस्तम्भवासः फालं मे रक्षतु ध्वनिम् नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्वाहा मे पातु नृहरिः मुनिवर्यस्तुतिप्रियः नासं मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः स्वाहा सर्वविद्याधिपः पातु नृसिंहो रसना मम वक्त्रं पात्विन्दुवदनं सदा प्रह्लादवन्दितः स्वाहा पातु मे कण्ठम् स्कन्धौ भूधरार्थकृत् दिव्यास्त्रशोभितभुजो नृसिंहः पातु मे भुजौ स्वाहा करौ मे देववरदौ नृसिंहः पातु सर्वतः हृदयं योगिसाध्यश्च निवासं पातु मे हरिः स्वाहा पातु हिरण्याक्ष वक्षः कुक्षिविदारणः नाभिं मे पातु बृहरिः स्वनाभिब्रह्म संस्तुतः स्वाहा ब्रह्माण्डकोटयः कट्याम् यस्यासौ पातु मे कटिम् गुह्यं मे पातु गुह्यानाम् मन्त्राणाम् गुह्यरूपधि स्वाहा मनोभवः पातु जानुमीनररूपधृक् जङ्घे पातु धराभारहर्तायोऽसौ नृकेसरी स्वाहा सुरराज्यप्रदः पातु पादौ मे बृहरीश्वरः सहस्रशीर्षः पुरुषः पातु मे सर्वशस्तनम् स्वाहा पूर्वतः पातु महावीराग्रजोभितः महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ स्वाहा पश्चिमे पातु सर्वेषु दिशि मे सर्वतोमुखः नृसिंहः पातु वायव्याम् सौम्यां भीषणविग्रहः स्वाहा ईशान्यां पातु भद्रो मे सर्वमङ्गलदायकः
संसारभयतः पातु मृत्योर्मृत्युर्मृकेसरी स्वाहा। गर्जन्तम् गर्जयन्तम् निजभुजपटलम् स्फोटयन्तम् हरन्तम्। गर्जन्तम् गर्जयन्तम् निजभुजपटलम् स्फोटयन्तम् हरन्तम् स्वाहा। दिव्यन्तम् तापयन्तम् दिवि भुवि दितिजम् क्षेपयन्तम् क्षिपन्तम्। दिव्यन्तम् तापयन्तम् दिवि भुवि दितिजम् क्षेपयन्तम् क्षिपन्तम् स्वाहा। क्रन्दन्तम् रोषयन्तम् दिशि दिशि सततम् संहरन्तम् हरन्तम्। क्रन्दन्तम् रोषयन्तम् दिशि दिशि सततम् संहरन्तम् हरन्तम् स्वाहा। वीक्षन्तम् घूर्णयन्तम् करनिकरशतैर्दिव्यसिंहम् नमामि। वीक्षन्तम् घूर्णयन्तम् करनिकरशतैर्दिव्यसिंहम् नमामि स्वाहा। श्रीनरसिंह जय